हरये नमः गुरुवायूरप्पा चरणं नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा दशकं 18 भृगुचक्रवर्ती चरितम् जातस्य ध्रुवकुलये बधुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सभेन नामा तत्तोषव्यथितमदिः स राजवर्यः त्वत्पादे विहितमनावनं गतोऽभूत् पापो भिक्षितितलपालनाय वेनः बौरातैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजफलमेव सम्प्रशंसन् भूचक्रेधभयजनान्ययं न्यरौसीत् सम्प्राप्ते हितकथनाय तापसौखे मद्दोऽन्यो भुवनपतिर्न कश्चनेति ध्वन्निन्दावचनभरो मुनीश्वरैस्तैः साबाग्नौषलभदशामनायिवेनः दन्नाशात्कलजनभीरुघैर्मुनित्रैः दन्मात्राचिरपरिरक्षिते तदङ्गे त्यक्ताके परिमतिदातदोरुदण्डात् दोर्दण्डे परिमतिते त्वमाभिरासीः विज्ञातः पृथुरिति तापसोपदिष्टैः सूदात्यैः परिणुतभाविभूरिवीर्यः वेनार्त्या कबलिदसम्बधं दरिद्री आक्रान्तं निजधनुषा समामगार्षीः भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवात्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलक्षितानि यानि दानि स्वच्छन्तं सुरभिधनुमधुदुहस्तम् आत्मानं यजति मखैस्त्वयि दरिद्रधामन् आत्मानं यजति मखैस्त्वयि धृधामन् आरब्धे शततमवाजिमेदयाके स्पर्धालुषतमगयेत्यनीच वेषो कृत्वाश्वं दवदनयात् पराजितोऽभूत् देवेन्द्रं मुहुर्तिवाजिनं हरन्तं वक्नौ तं मुनिवरमण्डले जुगूषौ वृन्दाने कमलभवे क्रतो समाब्धौ साक्षात् त्वं मधुरिभुमैक्षदा स्वयं स्वं तत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्तं मुनिनिवहं हितानि संशन् ऐक्षिष्टाः सनगमुखान् मुनीन् पुरस्तात् विज्ञानं शनगमुखोदितं तदानः स्वात्मानं स्वयमघमो वदनान्तसेवी तत्तातृक्पृथुवपुरीश सत्वरं मे रोगौगं प्रशमय वादगेहवासिन् हरये नमः गुरुवायूरप्पा चरणं नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा।